శక్తి మహోత్సవం సువర్ణ అవకాశం. హైదరాబాద్ లో జరిగే నవగ్రహ హోమాల్లో మీరు పాల్గొనండి. మందార కల్ప హరిచందన పారిజాత मध्ये शशांक मणिमंडित वेदि संस्थे अर्धेन्दु मौलि सुललाट षडर्थ नेत्रे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् केयूरहार कटांगद कर्णपूरे कांची कलाप मणिकांतल सद्दुकूले दुग्धान्न पात्र वर कांचन दर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् आली कदंब परिसेवित पार्श्वभागे शक्रादिभि मुकुलितांजलिभि पुरस्तात् देवी त्वदीय चरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् गंधर्वदेव ऋषिनारद कौशिकात्री व्यासांवरीश कलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमागम सूक्तमन्त्रैर् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् लीलावतांसि तव देवि ऋगादिवेदाः सृष्ट्यादिकर्म रचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् शब्दात्मिके शशिकलाभरणार्थदेहे शम्भोरुरस्थल निकेतन नित्यवासे दारिद्र्य दुःख भवहारिणि कात्वधन्या भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् संध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायाः सुता परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् अम्ब त्वदीय चरणाम्बुज संश्रयेण व्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्
एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम् कामाक्षि रक्षित जगत्त्रितयेन्न पूर्णे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजना प्रथितो न कामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि। मन्दारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डितवेदि संस्थे अर्धेन्दुमौलिसुललाटषडर्थनेत्रे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। केयूरहारकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्दुकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। आलीकदम्ब परिसेवितपार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। गन्धर्वदेवऋषिनारदकौशिकात्री व्यासाम्बरीशकलशोद्भवकश्यपाद्याः भक्त्या स्तुवन्ति निगमागमसूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। लीलावतांसि तव देवि ऋगादिवेदाः सृष्ट्यादिकर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। शब्दात्मिके शशिकलाभरणार्थदेहे शम्भोरुरस्थल निकेतन नित्यवासे दारिद्र्यदुःखभवहारिणि का त्वदन्या भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायाः सुता परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्।
सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे माम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् अम्ब त्वदीयचरणाम्बुजसंश्रयेण व्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम् कामाक्षि रक्षित जगत्त्रितये न पूर्णे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजना प्रथितो न कामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि मन्दारकल्पहरिचन्दनपारिजात मध्ये शशाङ्कमणिमण्डितवेदिसंस्थे अर्धेन्दुमौलिसुललाटषडर्थनेत्रे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् केयूरहारकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्दुकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् आलीकदम्ब परिसेवितपार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् गन्धर्वदेवऋषिनारदकौशिकात्री व्यासाम्बरीशकलशोद्भवकश्यपाद्याः भक्त्या स्तुवन्ति निगमागमसूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् लीलावतांसि तव देवि ऋगादिवेदाः सृष्ट्यादिकर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्
शब्दात्मिके शशिकलाभरणार्थदेहे शम्भोरुरस्थल निकेतन नित्यवासे दारिद्र्य दुःख भवहारिणि कात्वधन्या भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायाः सुता परिजनातिथयो न कामाः भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे माम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् अम्ब त्वदीयचरणाम्बुजसंश्रयेण व्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम् कामाक्षि रक्षित जगत्त्रितये न पूर्णे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजना प्रथितो न कामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि मंदारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डितवेदि संस्थे अर्धेन्दुमौलिसुललाटषडर्थनेत्रे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् केयूरहारकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्दुकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् आलीकदम्ब परिसेवित पार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्
गन्धर्वदेवऋषिनारदकौशिकात्री व्यासाम्बरीशकलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमागमसूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। लीलावतांसि तव देवि ऋगादिवेदाः सृष्ट्यादिकर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम्। भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। शब्दात्मिके शशिकलाभरणार्थदेहे शम्भोरुरस्थल निकेतन नित्यवासे दारिद्र्यदुःखभवहारिणि का त्वदन्या। भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायाः सुता परिजनातिथयो न कामाः। भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे माम्। भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। अम्ब त्वदीयचरणाम्बुजसंश्रयेण व्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दम्। भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम्। कामाक्षि रक्षित जगत्त्रितयेन पूर्णे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजना प्रथितो न कामाः। प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि। मन्दारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डितवेदि संस्थे अर्धेन्दुमौलिसुललाटषडर्थनेत्रे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्।
केयूरहारकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्दुकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। आलीकदम्बपरिसेवितपार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। गन्धर्वदेवऋषिनारदकौशिकात्री व्यासाम्बरीशकलशोद्भवकस्यपाद्याः भक्त्या स्तुवन्ति निगमागमसूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। लीलावतांसि तव देवि ऋगादिवेदाः सृष्ट्यादिकर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। शब्दात्मिके शशिकलाभरणार्थदेहे शम्भोरुरस्थल निकेतन नित्यवासे दारिद्र्यदुःखभवहारिणि कात्वधन्या भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायाः सुता परिजनातिथयोन्न कामाः भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे माम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। अम्ब त्वदीयचरणाम्बुजसंश्रयेण व्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम् कामाक्षि रक्षित जगत्त्रितयेन्न पूर्णे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजना प्रथितो न कामाः
प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि मन्दारकल्पहरिचन्दन पारिजात मध्ये शशाङ्कमणिमण्डितवेदि संस्थे अर्धेन्दुमौलिसुललाटषडर्थनेत्रे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् केयूरहारकटाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तलसद्दुकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् आलीकदम्ब परिसेवितपार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् गन्धर्वदेवऋषिनारदकौशिकात्री व्यासाम्बरीशकलशोद्भवकस्यपाद्याः भक्त्या स्तुवन्ति निगमागमसूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् लीलावतांसि तव देवि ऋगादिवेदाः सृष्ट्यादिकर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् शब्दात्मिके शशिकलाभरणार्थदेहे शम्भोरुरस्थलनिकेतन नित्यवासे दारिद्र्यदुःखभवहारिणि का त्वधन्या भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधामि पितृदेवगणार्तिहन्त्री जायाः सुता परिजनातिथयोन्न कामाः भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे माम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् अम्ब त्वदीयचरणाम्बुजसंश्रयेण
ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दम् भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रम् कामाक्षि रक्षित जगत्त्रितये न पूर्णे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् भक्त्या पठन्ति गिरिजा दशकं प्रभाते मोक्षार्थिनो बहुजना प्रथितो न कामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि